ॐ नमो आदेश गुरुजोको आदेश शून्याकाशा शून्यधरती ॐ सोऽहं सञ्जीवनकाया बीचमयमकापासा गुरु अविनाशि खेलरचाया तन्तरसंयोगे सञ्जीवनबाला कुरु मन्त्र रजति गोरखबाला हृदे हिले गिल चालन देखो सिद्धो चले पुतला देखो अहासे आया को न को जाना को न पुरुष ने छाया अगम आया निगम को जाना गुरु अविनाशी ने दीनी छाया घटे घटे पाताला चंद्र सुरसाला काकभरे सिद्धमे मुखपरसेनूरा अवधूतशङ्कजडे शिव पूजयेला पावे मोक्षद्वारा मृत्युञ्जयाय विद्महे बालाय धीमहि तन्नो पितृ प्रचोदयात् सद्गुरु भागो बानी देव पितरा हम देवतपानि गतगहावेरजकरे पूनव चन्दामावस सरे पितर हो शुक्र मनावे गङ्गा मैया सुरग पठावे कौन कौन से पितर सुरगा गये परप्रसन्न भये बालबिमचारे निपुरतनागा पितरो गिरस्त रड़बुवा मड़बुवा छोटे बड़े खरे ऊंचे नीचे आगे पिछले पितर प्रसन्न भयरी प्रसन्न भये बणिक चांडाल प्रसन्न भये सबन को सुर्ग पठावे लोको जोगन विमान चढ़ावे जावो जावो पितरो देवा सुरग सुख भोगो अमे न सतावो जो सतावो जो घोटा खावो मेरी भक्ति गुरुके शक्ति मन्त्रसा च पिण्डकाचा पुरोमन्त्र नाम अर्चिनामूर्तीनां पितॄणां नाम दीप्त तेजसा नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां न तेनां मजोस्तता सप्तर्षीणां तथा अन्येषां नमस्यामि कामदान् मनवादीनां मुनीन्द्राणां चन्द्राचन्द्रमसोस्तथा नाम नमस्याहं सर्वान् पितॄन् सप्तो ददावती नक्षत्राणां ग्रहाणाञ्च वायव्यां नरभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रुंश्च सर्वलोकमनस्कृतान् अक्षय्य सदा दातून् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरोभ्यष्ट सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यष्टथा लोकेशो सप्ततु तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदैववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यतात्यैतदशे शतः एते तु तेजसे च चेते सोमाग्निमूर्तयः जगस्व तथा ब्रह्मस्विन ते्यो अखिलेभ्यो योगेभ्य पितृभ्यो यतमसा नमो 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 नमस्ते प्रसूदंत स्वधाज नमो आदेश गुरज को आदेश शून्य शून्य धरती शून्य ज्योति प्रकाश ओम सोहम संजीवन काया अविनाशी का खेल रचाया तंतर संजोगी संजीवन बाला पुरो मंत्र जी गोरख बाला हृदय गिल चालन देखो सिद्धू चले पुतला देखो कहा से आया कौन को जाना कौन पुरुष ने दीनी छाया को जाना गुरु अविनाशी ने दीनी छाया घटे आकाश घटे पाताला गत गंगा भरपूर चंद्र सुरशाला आकभरे सिद्ध मे मुख से नूरा अवधूत शंकजडे शिव पूजयेला प्राणीपावे मोक्षद्वारा मृत्युञ्जयाय विद्महे सञ्जीवनबालाय धीमहि तन्नो पितृः प्रचोदयात् सद्गुरुगोरखभागोवाणी देवपितराहमदेवतपानि गतगहावे सूरजकरे पूनवचन्दामावससरे पितरहो शुकरमनावे गंगामया सुर्ग पठावे ओनकोनसे पितर सुरगा गये परप्रसन्न भए बालविमचारी निपुरतनागा पितरोगिरस्त व्याबठावे रडवुवा मडवुवा छोटे बडे खरे कुंचे नीचे आगे पिछले पितरप्रसन्न भए भिरामन चतरी प्रसन्न भए बड़ी चांडाल प्रसन्न भय सबन को सुख पठावे हमें जावो जावो न सतावो जो सतावो जो हनुमान का घोटा खावो मेरी भक्ति गुरु की शक्ति मंत्र साचा पिंड काचा पुरो मंत्र ईश्वर वाचा अर्चिनाम मूर्तीनाम पितृणाम दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां न ते रां चक्षुर्मारे मजोस्तदा तथा अन्येषां ता नमस्यामि कामदान् मनवादीना मुनीन्द्राणां चन्द्राचन्द्रमसोस्तदा नाम नमस्याहं सर्वान् पितॄं सप्तो ददावति नक्षत्राणां ग्रहाणां च वायव्यां नरभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रूंश्च सर्वलोकमस्कृतान् अक्षय्यसदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापदे कश्यपाय सोमाय वरुणाय च योगेश्वरोभ्यष्ट सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यष्टथा लोकेशो सप्त तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदेववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यता चैतदशे एते तु जे, ते चेते सेये चेते सोमाग्निमूर्तयः जगस्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगेभ्यः पितृभ्यो यतमानसः नमो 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 नमस्ते प्रसीदन्तु स्वधा भुजः ॐ नमो आदेश गुरुजुको आदेश शून्याकाशा शून्यधरती ॐ सोऽहं सञ्जीवनकाया बीचयमयमकापासा गुरु अविनाशी खेलरचाया बाला, बाला। हृदय हिले गिल चालन देखो सिद्धो चले पुतला देखो से आया कोन को जाना, कौन पुरुष ने छाया आगम आया निगम को जाना गुरु अविनाशी ने दीनी छाया घटे आकाश घटे पाताला गत गंगा भरपूर चंद्र आक भरे सिद्ध में मुखबर से नुरा अवधूत शे शिव पूजयेला प्राणी पावे मोक्ष द्वारा मृत्युंजयाय विदमहे सञ्जीवनबालाय धीमहि तन्नो पितृः प्रचोदयात् सद्गुरुगोरखभागोपाणी देवपितराहमदेवतपानि गतगहावे सूरजकरे पूनवचन्दामावस सरे पितरः शुक्रमनावे गङ्गामय्या पठावे कौन कौन से पितर सुरगा गए पर प्रसन्न भये बाल विमचारी निपुरत नागा पितरो गिरस्त व्याबाए रड़बुवा मड़बुवा छोटे बड़े खरे ऊंचे नीचे आगे पिछले पितर प्रसन्न भये विराम न छतरी प्रसन्न भये वणिक चांडाल प्रसन्न भये सबन को सुरग पठावे लोको जोगन विमान चढ़ावे जावो, जावो पितरो देवा सुर्ग सुख भोगो हमें न सतावो जो सतावो जो हनुमान का घोटा खावो मेरी भक्ति गुरु की शक्ति मंत्र पिंड पिंडकाचा पुरो मंत्र ईश्वर वाचा पितृ नाम, नाम, नाम दीप्त तेजसा नमस्यामि सदा ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां न ते रां चक्षुर्मारे चक्षु मजोस्तथा सप्तर्षीणां तथा अन्येषां तान् नमस्यामिकामदान् मनवादीना मुनीन्द्राणां नाम नमस्याहं सर्वान् पितॄं सप्तो ददावति नक्षत्राणां ग्रहाणां च वायव्यां नरभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रुंश्च सर्वलोकमनस्कृतान् अक्षय्यसदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरो योगेश्वरोभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्चा लोकेशो सप्त तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषी सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदैववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यत चेतदशे एते तु तेजसे ये जे, सेये चेते सोमाग्निमूर्तयः जगस्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगेभ्य पितृभ्यो यतमानसः नमो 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 नमस्ते प्रसीदन्तु स्वधा भुजः देश गुरुजुको आदेश गुरु शून्यकाशा शून्यधरति शून्यज्योतिप्रकाशां सोहं संजीवनकाया बीचमयमकापासा गुरु अविनाशि खेलरचाया तन्तरसंयोगे संजीवनबाला पुरो मन्त्र जती गौरख भाला, हिरदे हिले गिलचालन देखो, सिद्धु चले पुतला देखो, तहासे आया कौन को जाना, कौन पुरुषने दीने छाया अगम आया निगम को जाना, गुरु अविनाशे ने दीने च्छाया, घटे घटे पाताला चंद्र सुरसाला काकभरे सिद्धमेसेनोरा अवधूतशङ्कजडे शिव पूजयेला प्राणी पावे मोक्षद्वारा मृत्युञ्जयाय विद्महे बालाय धीमहि तन्नो पितृ प्रचोदयात् भागो बानी देव पितराहमदेव हम गतगावे सूरजकरे पूनव चन्दा मा वस सरे पितर हो शुक्र मनावे गङ्गा मैया सुरग पठावे कौन कौन से पितर सुरगा गये परप्रसन्न भये बालबिमचारी निपुरतनागा पितरो गे रस्त व्या मडबुवा छोटे बड़े खरे ऊंचे नीचे आगे पिछले पितर प्रसन्न भये बिरामन छतरी प्रसन्न भये वडीक चांडाल प्रसन्न भये सबनको स्वर्ग पठावे लोको जोगन विमान चढ़ावे जावो जावो पितरो देवा सुख भोगो मे न सतावो जो सतावो जो हनुमान का घोटा खावो मेरी भक्ति गुरु के शक्ति मंत्र मन्त्रसा च पुरो मंत्र ईश्वर वाचा अर्चिनाम पितृ नाम दीप्त तेजसा नमस्यामि सदा ध्यानि नाम दिव्य चक्षुषा इन्द्रादीनां न तेरां चक्षुर्मारी मजोस्तता सप्तर्षीणां तथा अन्येषां तान् नमस्यामि कामदान् मनवादीनामुनीन्द्राणां चन्द्राचन्द्रमसोस्तथा नाम नमस्याहं सर्वान् पितॄन् सप्तो ददावती नक्षत्राणां ग्रहाणां च वायव्यां नरभस्तथा या वापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रुंश्च सर्वलोकमनस्कृतान् अक्षय्य सदा दातॄन् नमस्येऽहं घृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरोभ्यष्ट सदा नमस्यामि घृताञ्जलिः नमो गणेभ्यः सप्तभ्यष्टथा लोकेशो सप्ततु तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदैववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यता चैतदशे एते तु तेजसे ये चेते सोमाग्निमूर्तयः जगस्व तथा ब्रह्मस्विन अखिलेभ्यो योगेभ्य पितृभ्यो यतमसा नमो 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 नमस्ते भुजः ॐ नमो आदेश गुरुजयको आदेश शून्य शून्य धरती शून्य ज्योति प्रकाश ओम सोहम संजीवन काया अविनाशी का खेल रचाया तंतर संजोगी संजीवन बाला पुरों मंत्र रजते गोरख बाला हृदय गिल चालन देखो सिद्धू चले पुतला देखो कहा से आया कौन को जाना कौन पुरुष ने दीनी छाया अगम आया निगम को जाना गुरु अविनाशी ने दीनी छाया घटे आकाश घटे पाताला गत गंगा भरपूर चंद्र सुरशालाकभरे सिद्ध मे मुख पर नूरा अवधूत शंकज शिव पूजयेला प्राणीपावे मोक्षद्वारा मृत्युञ्जयाय विद्महे सञ्जीवनबालाय धीमहि तन्नो प्रचोद भागो हम देवत पानी, गत प्रचोदयात् सद्गुरुगोरखभागोपाणी देवपितराहमदेवतपानि गतगहावे सूरजकरे पूनवचन्दामावससरे पितरहो शुकरमनावे गंगामयया सुर्ग पठावे ओनकोनसे पितर सुरगा गये पर प्रसन्न भये। बाल भिमचारी निपुरतनागा पितरोगि रस्त व्याबढ़ाए। रडवुवा मडवुवा छोटे बडे खरे। उंचे नीचे आगे पिछले पितर प्रसन्न भये। भिरामन चतर बड़ी कण्डाल प्रसन्न भय सबन को सुर्ग पठावे लोको जोगन विमान चढ़ावे जावो जावो पितुर सुग सुख भोगो हमें न सतावो जो सतावो जो हनुमान का घोटा खावो मेरी भक्ति गुरु की शक्ति मन्त्रसा च पिण्डका च पुरोमन्त्र ईश्वरवाचा अर्चिनाम मूर्तीनां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां न तेरां चक्षुर्मारे मजोस्तथा सप्तर्षीणां तथा अन्येषां ता नमस्यामि कामदान् मनवादीना मुनीन्द्राणाम् चन्द्राचन्द्रमसोस्तथा नाम नमस्याहं सर्वान् पितॄन् सप्तो ददावती नक्षत्राणां ग्रहाणां च वायव्यां नरभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रूंश्च सर्वलोकमनस्कृतान् अक्षय्यसदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरोभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्चा लोकेशो सप्त तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदैववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यता चेत दशे एते तु तेजसे चेते जे, सेये चेते सोमाग्निमूर्तयः जगस्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगेभ्यः पितृभ्यो यतमा नमो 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 नमस्ते प्रसीदंत स्वधाज नमो आदेश को आदेश शून्यकाश शून्य धरती शून्य ज्योति प्रकाश ओं सोहम संजीवन काया बीच जमयम का गुरु अविनाशी खेलरचाया कुरो गोरख गोरखबाला हृदय हिले गिलचालन देखो, सिद्धु चले पुतला देख से आया कोन को जाना, कौन पुरुष ने छाया अगम आया निगम को जाना गुरु अविनाशी ने दीनी छाया घटे आकाश घटे पाताला गंगा भरपूर चंद्र आक भरे सिद्ध में मुखबर से नूरा अवधूत शे शिव पूजयेला प्राणी पावे मोक्ष द्वारा मृत्युंजया सञ्जीवनबालाय धीमहि तन्नो पितृः प्रचोदयात् सद्गुरुगोरखभागो वाणी देवपितराहमदेवतपानि गतगहावे सूरजकरे पूनवचन्दामावसस सरे पितरहो शुकरमनावे गङ्गामय्या पठावे कौन कौन पितर सुरगा गये पर प्रसन्न भये बाल विमचारी निपुरत नागा पितरो गिरस्त व्या बढ़ाए रड़बुआ छोटे बड़े खरे ऊंचे नीचे आगे पिछले पितर प्रसन्न भये विराम न छतरी प्रसन्न भये वणिक चांडाल प्रसन्न भये सबन को सुरग पठावे लोको जोगन विमान चढ़ावे जावो जावो ोको सुख भोगो हमें न सतावो जो सतावो जो हनुमान का घोटा खावो मेरी भक्ति गुरु की शक्ति साचा पिंड काचा पुरो मंत्र ईश्वर वाचा पितृ नाम, नाम, नाम दीप्त तेजसा नमस्यामि सदा तम ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां न तेरां मजोस्तता सप्तर्षीणां तथान्येषां ता नमस्यामि कामदान् मनवादीनामुनीन्द्राणां चन्द्राचन्द्रमसोस्तदा नाम नमस्याहं सर्वान् पितॄन् सप्तो ददावति नक्षत्राणां ग्रहाणां च वायव्यां नरभस्तथा यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनश्रूंश्च सर्वलोकमस्कृतान् अक्षय्यसदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरोभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यष्टथा लोकेशो सप्ततु तु स्वयं भुवे नमस्यामि ब्रह्मणो योगचक्षुषी सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अनिरूपां सदैववान्यान् नमस्यानि पितॄनहम् अग्निशोमयं विश्वं यतदेतदशे शतः एते तु तेजसे सेये जे, चेते सोमाग्निग्मूर्तयः जगस्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योखिलेभ्यो योगेभ्य पितृभ्यो यतमानसः नमो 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 नमस्ते प्रसीदन्तु भुजः